कृष्णमय जी की जय हो। भगवान भोलानाथ जी महाराज की जय। सद्गुरु महाराज भक्ति प्रिया जी की, माता रुक्मणी देवी साहेब की जय हो। सब संतों की जय हो। बांके बिहारी लाल की जय हो। राधे सरकार की जय हो। सत्य सनातन धर्म की जय हो। आयो लाल सबई चो झूलेलाल। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्हि देवो महेश्वरा गुरुर्साक्षात् परब्रह्मा तस्मै श्री गुरुवे नमः। अखंड मंडलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरुवे नमः। तस्मै श्री गुरुवे नमः। वक्रतुंड महाकाय कोटि सूर्य समाप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तु।